आस्वाद्यं जगदास्वाद्यं तत्त्वज्ञानविशेषम् अन्यत्र लभ्यते किन्तु प्रमाणं परमं श्रुतिः आश्रयन्तेषु सर्वेषु रामायणमेव च सर्वतः सर्वारभ्या निजशून्या वेदे शुष्कवादता हे चिन्यान्नदस्ति यादिना सर्वे ते विलयं यान्ति मिथ्याफलायिनः नास्तिका वेदनिन्दिताः पाखण्डा वेददूषिताः एते सर्वे विनश्यन्ति मिथ्याचारप्रवर्तकाः यज्ञदान तपः कर्म स्वाध्यायनिरतो भवेत् एषैव हि श्रुतियुक्तः सत्यधर्मः सनातनः सत्यधर्मः सनातनः सत्यधर्मः सनातनः एष आदेशः एष उपदेशः एतदनुशासनं यज्ञधर्मं चरामि दानधर्मं चरामि तपोधर्मं चरामि कर्मधर्मं चरामि स्वाध्यायधर्मं चरामि पुनरपि यज्ञधर्मं चरामि पुनरपि दानधर्मं चरामि पुनरपि तपोधर्मं चरामि पुनरपि कर्मधर्मं चरामि पुनरपि स्वाध्यायधर्मं चरामि पुनरपि यज्ञधर्मं चरामि पुनरपि दानधर्मं चरामि पुनरपि तपोधर्मं चरामि पुनरपि कर्मधर्मं चरामि पुनरपि